अहं ध्येयमन्त्रं वदामि। पठामि संस्कृतं नित्यं, पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैयं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। वयं पंचम पुस्तकस्य तथा षष्ठ पुस्तकस्य विषयान् पठन्तः स्मः कोविदपाठे। षष्ठ पुस्तकस्य महद्वचनं, पुस्तकसंख्या 6, तत्र महद्वचनम्। आपत्काले च सम्प्राप्ते यन्मित्रं मित्रमेव तत् इति तत्र विषयः। आपत्काले च सम्प्राप्ते यन्मित्रं मित्रमेव तत्। सामान्यतः एव तत्र अन्वयः अस्ति, किञ्चित् परिवर्तनम्। आपत्काले सम्प्राप्ते यत् मित्रं तदेव मित्रम्। अत्र च इति पदं बहु अर्थम् आवहति इति वक्तुं न शक्नुमः। तत्र पादपूर्णार्थमेव अत्र च शब्दः अस्ति इति भासते। अतः आपत्काले सम्प्राप्ते सत्सप्तमी प्रयोगः इति वयं शिक्षापाठे पठितवन्तः। आपत्काले सम्प्राप्ते इत्युक्ते आपत्कालः यदा सम्प्राप्तः तदा, यदा आपत्कालः प्राप्तः, सम्प्राप्तः प्राप्तः, यदा आपत्कालः आगच्छति तदा इति अर्थः। आपत्काले यत् मित्रं तदेव मित्रम् इति अत्र सरलविषयः एव उक्तः अस्ति। अतः किञ्चित् अर्थदानमपि अत्र अस्ति। आपत्काले यः साहाय्यं करोति सः एव वस्तुतः मित्रं भवति। केट्टिलुम् उण्डोर् उरुदि किळञ्जरे नीट्टि अलप्पदोर् पोल् इति तिरुवळ्ळुवर् वचनमस्ति। कष्टकाले एकं प्रयोजनं किमिति चेत् मित्रबन्धूनां स्वभावं ज्ञातुं वयं शक्नुमः इति वदति। समानतात्पर्यमेव एतद् महद्वचनमपि वदति इति वक्तुं शक्नुमः। अत्र सप्तमी प्रयोगः अस्ति इति व्याकरणविषयः। पुनः महद्वचनं समाप्य वयम् अग्रे गच्छामः। समासः इति विषयः पुस्तकसंख्या 6 मध्ये इदानीम् अस्माभिः पठनीयम्। सामान्यतः चतुर्विधानां समासानां मध्ये वयं त्रिविधानां समासानां विषयं सम्पूर्णतः दृष्टवन्तः। त्रिविधानां समासानां विषयः सम्पूर्णतः दृष्टः। तत्पुरुषसमासः आरम्भे, तदनन्तरं द्वन्द्वसमासः, पुनः बहुव्रीहिसमासः अपि वर्गद्वये दृष्टः इति द्वितीय तृतीय चतुर्थसमासाः अत्र दृष्टाः। अवशिष्टः समासः प्रथमः समासः अव्ययीभावसमासः। तस्मिन् विषये षष्ठपुस्तके एव अस्ति, अतः वयमपि इदानीं तत् पश्यामः। अव्ययीभावः समासस्य एकः भेदः एषः अव्ययीभावः। एतस्य स्वभावः कः? प्रायः पूर्वपदार्थप्रधानः अव्ययीभावः। यद् आरम्भवर्गे एव वयं दृष्टवन्तः। प्रायः इति वदामः इत्युक्ते अधिकतया इति अर्थः। अव्ययीभावः अधिकतया पूर्वपदार्थप्रधानः भवति। बहु अपवादरूपेण, विधिविलक्षणरूपेण उत्तरपदार्थः उभयपदार्थः सर्वम् अस्ति। उभयपदार्थः अपि न, उत्तरपदार्थः अस्ति, तत्सर्वं न आवश्यकं। सर्वसमासेषु अपि अपवादः, एक्सेप्शन् अस्ति, विधिविलक् अस्ति, किन्तु अधिकतया यदस्ति तद्वदामः। प्रायः पूर्वपदार्थप्रधानः अव्ययीभावः। प्रायः पूर्वपदम् अव्ययं भवति। समस्तपदं किं भवति इति अन्नं। पूर्वपदं यदस्ति तद् प्रायः एकम् अव्ययं पदं भवति।
उपकृष्णम् इति वयम् उदाहरणं वदामः। तत्र पूर्वपदं किम्? उप इति पदम् एकम् अव्ययं पदम्। अतः अव्ययीभावसमासे प्रायः पूर्वपदम् एकम् अव्ययं पदं भवति। अनन्तरं प्रायः समस्तपदम् अव्ययं भवति। अत्र प्रायः इति उक्तं वस्तुतः सर्व अव्ययीभावसमासः अपि अव्ययं पदमेव। अत्र प्रायः इति पदं न आवश्यकम्। अत्र अन्यस्थानद्वये प्रायः इति उक्तं कारणम् एक्सेप्शन्स् अस्ति, विधिविलक् अस्ति, किन्तु अत्र तथा नास्ति, प्रायः इति न आवश्यकम्। अव्ययीभावसमासे सर्वसमस्तपदानि अपि अव्यय रूपमेव, अव्ययं पदमेव भवति। तर्हि किमर्थं प्रायः इति दत्तम्? अत्र नपुंसकलिङ्गम् इव च भवति इति यद् दत्तं तत्र प्रायः इति विषयः। उपकृष्णम् इति प्रयोगः अस्ति किल, दर्शने नपुंसकलिङ्गम् इव अस्ति किल, कृष्णः इति पुल्लिङ्गः, उपकृष्णम् इति वयं यदा वदामः नपुंसकलिङ्गपदम् इव अस्ति किल, तद् प्रायः भवति। अधिकस्थानेषु तथा भवति। प्रायः इति शब्दस्य अर्थं सम्यक् जानीमः इति अहं विश्वासं करोमि। तमिळ्भाषया एरत्ताळ किट्टतट्ट, आङ्ग्लभाषया प्राबब्लि, पेरुम्बालुम् इति तमिळ्भाषया वदामः, एव प्रायः इति पदस्य अर्थः। अत्र पेरुम्बालुम् इति किमर्थं वदामः? समस्तपदम् अव्ययं पदमेव सर्वदा, प्रायः नपुंसकलिङ्गम् इव भवति, तदर्थं तत्। चतुर्थविषयः, अव्ययीभावसमासः अनेकविधः अस्ति। 30 सन्ति इति समासपुस्तकं यदस्ति, संस्कृतभारत्याः समासः इति पुस्तकं तत्र अस्ति। 33 अथवा ततोपि अधिकविधाः इति। तावत् वयम् इदानीं न पठामः। कोविदपुस्तके 6 विधाः दत्ताः, ते 6 विधाः एव अत्र पाठ्यन्ते। अत्र वयं तदेव पठामः। पुनरेकवारम् एतद् विषयं स्मृत्वा अग्रे गच्छामः। प्रायः पूर्वपदार्थप्रधानः अव्ययीभावः, तद् पूर्वपदं प्रायः अव्ययमेव भवति। उपकृष्णं यथा शक्ति इति उदाहरणानि पश्यामः, पूर्वपदं प्रायः अव्ययमेव भवति। पुनः समास अनन्तरं समस्तपदं यदस्ति तद् अव्ययं भवति, प्रायः नपुंसकलिङ्गमिव तस्य रूपं भवति। एवम् अनेकविधाः अव्ययीभावसमासाः सन्ति। ते के इति चेत्, प्रथमं समीपार्थकः। पुस्तके एकक्रमः दत्तः, समानक्रमेण अत्र अहं पाठयन्नस्मि। समीपार्थकः अव्ययीभावः, तद् नाम पुस्तके नास्ति, कोविदपुस्तके नास्ति, समासपुस्तके नाम दत्तमस्ति, तस्य आश्रयेण एतद् लिखितं। समीपार्थकः किम् उदाहरणं? समस्तपदं किम्? उपकृष्णम्। उप इति पदम् उपयुज्य, पूर्वपदम् उपयुज्य वयं यत् समस्तपदं कुर्मः तत् पदमेव समीपार्थक अव्ययपदं भवति, समीपार्थक समस्तपदं भवति। उपकृष्णम् कः अर्थः? समस्तपदस्य विग्रहवाक्यं किम्? उपकृष्णम् इत्यस्य कृष्णस्य समीपे। उप इति पदस्य अर्थः समीपे। विग्रहवाक्यम् एवं भवति। आरम्भवर्गे दृष्टवन्तः उपकृष्णं कृष्णस्य समीपे। वाक्य उदाहरणमपि वयं पश्यामः। कुचेलः उपकृष्णं तिष्ठति। कः अर्थः? कुचेलः कृष्णस्य समीपे तिष्ठति, तावदेव। कृष्णः अस्ति, समीपे कुचेलः अस्ति। एकः पृच्छति कुचेलः कुत्र इति पृच्छति, तदा अन्ये एकः वदति कुचेलः उपकृष्णं तिष्ठति कृष्णस्य समीपे। किन्तु उपकृष्णम् इति पदं पश्यतु, अतः उपकृष्णे इति नास्ति, सप्तमी एव। कुत्र? समीपे। कुत्र इति प्रश्नस्य उत्तरं सप्तम्यर्थे भवति, सप्तमी विभक्त्यां भवति, वयं जानीमः, परिचयं पठितवन्तः। अत्र सप्तमी विभक्ति अर्थः चेदपि उपकृष्णे इति नास्ति। किमर्थं? तत् अव्ययं पदम्। दर्शने नपुंसकलिङ्गम् इव अस्ति। फलं
गृहम् इव उपकृष्णम् इति अस्ति। तदेव उक्तवन्तः। अव्ययीभाव समासस्य स्वभावः एषः। कुचेलः उपकृष्णं तिष्ठति। समीपार्थकः। तत्र कृष्ण इति उत्तरपदं निष्कासयामः, अन्यपदं स्थापयामः चेत् वयं भिन्नसमस्तपदं कर्तुं शक्नुमः। उदाहरणार्थं वृक्षस्य समीपे कथं वदामः? उपवृक्षम्। मार्गस्य समीपे उपमार्गम्। मन्दिरस्य समीपे उपमन्दिरम्। एवं प्रयोगः भवति। द्वितीयविधः अव्ययीभावः। सप्तम्यर्थकः अव्ययीभावसमासः। सप्तम्यर्थः, सप्तमी विभक्त्यर्थः अत्र भवति। तत् किम्? समस्तपदम् अध्यासन्दम्। पुस्तके अध्यहरि इति दत्तमस्ति। अहम् अन्य उदाहरणं स्वीकृतवान्। अध्यासन्दम्। अत्र पदद्वयं किं? समासे पूर्वपदम् उत्तरपदं द्वयमस्ति। अत्र पूर्वपदं किम्? अधि। उत्तरपदं किम्? आसन्द। वस्तुतः आसन्द इति उत्तरपदं यदा अव्ययीभावसमासः भवति तदा नपुंसकलिङ्गम् इव किम् आगच्छति वयं जानीमः। अध्यासन्दम्। अधि आसन्दम् अध्यासन्दम्। अत्र यण् सन्धिः अपि भवति। कः अर्थः? विग्रहवाक्यम् आसन्दे इति रक्तवर्णे भवेत्। इति अर्थः। आसन्दे इति सप्तम्यर्थः। इति न, आसन्दे इति अर्थः। आसन्दम् अध्यासन्दम् इत्यस्य अर्थः कः? आसन्दे इति। वाक्य उदाहरणं किं? सभानायकः अध्यासन्दम् उपविशति। कुत्र उपविशति? आसन्दे। तावदेव। सप्तम्यर्थः। उत्तरपदस्य सप्तमी विभक्तिं कुर्मः चेत् यः अर्थः स एव अर्थः अधि इति पदेन समासं कुर्मः चेदपि। आसन्दः आसन्दे उपविशति, अध्यासन्दम् उपविशति। व्याघ्रः अधिवनं वसति, वने वसति इत्यर्थः। एवं प्रयोगः भवितुम् अर्हति। अधि इति पूर्वपदमस्ति, तत्पदमपि अव्ययं पदमेव। तदेव उक्तवन्तः। प्रायः अव्ययीभावसमासे पूर्वपदम् अपि एकम् अव्ययं पदं भवति। अध्यासन्दम् इति उदाहरणम् अवगतवन्तः इति चिन्तयामि। अग्रे तृतीयं विधं पश्यामः। अभावार्थकः। अत्र समस्तपदं किं? निर्मक्षिकम्। मक्षिका अर्थं जानीमः। मक्षिका तमिळ्भाषया ई इति वदामः। धेनोः उपरि सर्वम् उपविशति, मनुष्याणाम् उपरि अपि उपविशति। ई इति तमिळ्भाषया वदामः मक्षिका। समस्तपदं किं? निर्मक्षिकम्। पूर्वमेव उक्तवन्तः अव्ययीभावसमासे नपुंसकलिङ्गम् इव रूपं भवति। अत्र पूर्वपदं किं? निर् इति पूर्वपदं, मक्षिका इति उत्तरपदं। तद्द्वयं मिलित्वा निर्मक्षिकम् इति पदम् आगच्छति। अस्य अर्थः कः? विग्रहवाक्यं पश्यामः। विग्रहवाक्यं मक्षिकानाम् अभावः। मक्षिकायाः अभावः इति चेदपि दोषः न, एकवचनं वा बहुवचनं वा। अभावः इति चेत् कः अर्थः? नास्ति, नास्ति इति, नास्तित्वम्। मक्षिका एव नास्ति इति चिन्तयतु, बहु शुद्धमस्ति तद् स्थानं। तर्हि किं वदामः? निर्मक्षिकम् इति वदामः। उदाहरणं, वाक्य उदाहरणं, गोशाला निर्मक्षिकम् अस्ति। गोशाला निर्मक्षिकम् अस्ति। गोशालां गच्छामः चेत् वयं जानीमः अनेकाः मक्षिकाः भवन्ति। किन्तु शुद्धं पालयति चेत्, स्वच्छतया वयं गोशाला संरक्षणं कुर्मः चेत् गोशाला कथं भवति? गोशाला निर्मक्षिकं भवति। निर्मक्षिकं मक्षिकानाम् अभावः, मक्षिकाः न सन्ति इत्यर्थः। निर्मक्षिकम् अभावार्थकः।
अत्र अवधेयविषयः कः इति पश्यामः। अवधेयं चेत् विशेष अवधानं विशेषश्रद्धां दत्वा पठनीयम् इति एककार्यमस्ति। अवधेयं किं तत्? आकारान्तस्त्रीलिङ्गः अकारान्तः भवति। मक्षिका इति उत्तरपदं किम् अभवत्? मक्षिक इति कृत्वा नपुंसकलिङ्गम् अभवत्। निर्मक्षिकम् इति केवलं निर् इति उपसर्गप्रयोगे, निर् इति पूर्वपदप्रयोगे एव इति नास्ति। अव्ययीभावसमासे एषः नियमः। अव्ययीभावसमासे उत्तरपदम् आकारान्तस्त्रीलिङ्गं चेत् समास समये किं भवति? तत् अकारान्तं भवति। निर् इति स्थाने उप इति चिन्तयतु। इदानीं गोशालायाः समीपे कथं वदामः? उपगोशालम्। गोशालां नास्ति, उपगोशालम्। कारणं किं? शाला आकारान्तः, अकारान्तः करणीयः, नपुंसकलिङ्गम् इव करणीयम्, अतः उपगोशालम्। एवं विशेषविषयः कः? अव्ययीभावसमासे आकारान्तस्त्रीलिङ्गपदम् उत्तरपदं यदस्ति तद् अकारान्तत्वं प्राप्नोति, नपुंसकलिङ्गरूपम् अपि प्राप्नोति, नपुंसकलिङ्गरूपम् इव। निर्मक्षिकम् इति अत्र उदाहरणम्। एवम् अन्यान्य उदाहरणानि भवति। जनानाम् अभावः निर्जनम्, मार्गः निर्जनम् अस्ति, एवं सर्वं प्रयोगः भवितुमर्हति। अस्तु, अग्रिमः विषयः अनतिक्रमणार्थकः। किम् इति पश्यामः। समस्तपदं यथाशक्ति। अत्र पूर्वपदं यथा, उत्तरपदं शक्ति। सरलमेव। अत्र कः अर्थः? विग्रहवाक्यं पश्यामः। शक्तिम् अनतिक्रम्य, शक्तिम् अनतिक्रम्य। अनतिक्रम्य इत्युक्ते कः अर्थः? अतिक्रम्य इत्युक्ते कः अर्थः? अतिक्रम्य, अतिक्रमणं करोति। इदानीं आञ्जनेयः किं कृतवान्? समुद्रस्य अतिक्रमणं कृतवान्, तद् अनन्तरं गतवान्। समुद्रः चेत् गन्तुं न शक्यते, सः ततोपि अग्रे गतवान्, अतिक्रमणं कृतवान्। एवं तद् अतिक्रम्य, अनतिक्रम्य। एका सीमा अस्ति चेत् तद् ततः बहिः न गच्छति, तदन्तः अस्ति इति अर्थः। अत्र यथाशक्ति इति शब्दस्य कः अर्थः? मम इति एका शक्तिः अस्ति। मम शक्तिः इति चेत् किम्? अहं 10 इड्ली खादामि, 15 इड्ली ददाति चेत् अहं किं करोमि? अहं खादितुं न शक्नोमि। तावदेव। शक्तिम् अतिक्रम्य अहं खादितुं शक्नोमि वा? न शक्यते। 10 एव मम शक्तिः, यतः शक्तिम् अनतिक्रम्य यथाशक्ति अहं खादामि। एवं दीपावलिसमये उपचारं करोति, यथेष्टं खादतु, यथेष्टं खादतु। 100 इड्लिकाः सन्ति इति वदति चेत् वयं किं वदामः? 100 इड्लिकाः अहं खादितुं न शक्नोमि, अहं यथाशक्ति खादामि। मम शक्तिम् अनतिक्रम्य, मम शक्ति अन्तः अहं यत् खादितुं शक्नोमि तद् खादामि। वाक्य उदाहरणं पश्यामः चेत् अहं यथाशक्ति संस्कृतकार्यं करोमि। संस्कृतप्रचारकार्यं, संस्कृतपाठनकार्यं वयं कुर्मः, तदा अस्माकं संशयः भवति, सा भगिनी बहु सम्यक् संस्कृतकार्यं करोति, अधिकसमयं मम तावत् ज्ञानं नास्ति, तावत् समयः नास्ति, अहं किं करोमि? तदा वयम् एतत् चिन्तयामः, अहं यथाशक्ति, मम शक्तिम् अनतिक्रम्य, मम शक्त्याः अग्रे गत्वा अहं कार्यं न करोमि, मम शक्त्याः अन्तः यथाशक्ति कार्यं करोमि इति अत्र विषयः। यथाशक्ति इति प्रयोगः अनतिक्रमणार्थः। यथा, एवं यथा ज्ञानं। महोदय श्लोकस्य अर्थं वदतु, एकः पृच्छति, वयं किं वदामः? अहं यथा ज्ञानं वदामि। यथा ज्ञानं, ज्ञानम् अनतिक्रम्य, मम ज्ञानं यावदस्ति तदन्तः अहम् अर्थं वक्तुं प्रयत्नं करोमि। अस्तु, अत्र अपि अवधेयविषयः एकः अस्ति। एतद् उदाहरणे अपि किं?
शक्तिः इति स्त्रीलिङ्गपदं वयं जानीमः, मतिः इव शक्तिः। किन्तु अत्र अव्ययीभावसमासे किम् अभवत्? यथाशक्ति एव, यथाशक्तिम् अपि नास्ति, यथाशक्तिः अपि नास्ति, यथाशक्ति इति मुख्यविषयः। कः विषयः? अवधेयविषयः इकारान्तस्य उकारान्तस्य अपि। अत्र उकारान्तं न दत्तवान्, शक्ति इति इकारान्तपदं, किन्तु उकारान्तमपि वयं चिन्तयितुं शक्नुमः। इकारान्तस्य उकारान्तस्य च पुल्लिङ्गस्य वा स्त्रीलिङ्गस्य वा विसर्गः न भवति अव्ययीभावसमासे। शक्तिः इति वदामः, यथाशक्तिः न, अथवा यथाशक्तिं नास्ति। कारणं किम्? नपुंसकलिङ्गम् इव इति उक्तवन्तः किल। इकारान्त नपुंसकलिङ्गपदं किम्? वारि। उत्तमं। वारि शब्दः कथं भवति रूपं? वारि, वारिणी, वारीणि, वारि, वारिणी, वारीणि। द्वितीयाविभक्त्यामपि इम् न भवति, विसर्गः अपि न भवति। एवमेव अत्र द्वितीया वा प्रथमा वा कापि विभक्तिः अपि नास्ति, अव्ययं पदं। पुनः नपुंसकलिङ्गम् इव इति वदामः इति कारणेन वारिशब्दवत् यथाशक्ति। एवं मतिः, मतिः इत्युक्ते ज्ञानं, यथामति। अहं यथामति अर्थं वदामि, यथा ज्ञानम् इति समानार्थः। एवं प्रयोगः। अत्र एतद् अव्ययीभावसमासस्य नियमः। केवलं यथा इति प्रयोगे इति मा चिन्तयामः। यत्र कुत्रापि अव्ययीभावसमासे इकारान्त शब्दः वा उकारान्त शब्दः वा पुल्लिङ्गं वा स्त्रीलिङ्गम् आगच्छति चेत् अव्ययीभावसमासे तत्र विसर्गः वा मकारः वा किमपि न भवति। केवलं तद् मूलपदं शक्ति तदेव भवति, गुरु। एवं वयं चिन्तयितुं शक्नुमः। अस्तु, अग्रिमभेदः अव्ययीभावसमासस्य योग्यतार्थकः अव्ययीभावसमासः। समस्तपदं किम्? अनुचिन्तनं। पुस्तके अनुरूपम् इति दत्तम्, अहम् अन्य उदाहरणं स्वीकरोमि। अनुचिन्तनम्, अनु इति पूर्वपदं, चिन्तन इति उत्तरपदम्। अत्रापि अनु इति पदम् अव्ययं पदमेव, पूर्वपदम् अव्ययं पदमेव। समस्तपदस्य अर्थः कः? विग्रहवाक्यं किं? चिन्तनस्य योग्यम्। चिन्तनस्य योग्यं, यत् चिन्तनं तद् योग्यं, तदनुसारम् इति वदामः किल। चिन्तनस्य योगम्, अनुचिन्तनं चेत् चिन्तनायोग्यम् इति अर्थः। उदाहरणं, वाक्य उदाहरणं किम्? सर्वे अनुचिन्तनं जीवनं प्राप्नुवन्ति। सर्वे कीदृशजीवनं प्राप्नुवन्ति? चिन्तनस्य योग्यं जीवनं प्राप्नुवन्ति। उत्तमचिन्तनं चेत् उत्तमजीवनं, मध्यमचिन्तनं चेत् मध्यमजीवनं, अधमचिन्तनं चेत् अधमजीवनम् इति। चिन्तनस्य योग्यं जीवनम्, अनुचिन्तनं जीवनं प्राप्नुवन्ति इति एवमेव अनुरूपम् इति पुस्तकस्य उदाहरणं। रूपस्य योग्यं, सीता रामयोः परस्पर अनुरूपता एवं वदन्ति, अनुरूपम्। अस्तु, वाक्य उदाहरणम् इति अस्ति। अग्रे योग्यतार्थः समाप्तः। अनन्तरं वीप्सार्थकः। एषः शब्दः अपि नूतनशब्दः इति चिन्तयामि। वीप्सार्थकः। वीप्सा इति चेत् कः अर्थः? क्रमशः। उदाहरणं तद् किम् इति अवगच्छामः किल। प्रतिगृहं कः अर्थः? एकैकगृहं क्रमेण। चिन्तयतु, एकः मार्गः अस्ति, तत्र 10 गृहाणि सन्ति। वयं किं कुर्मः? प्रतिगृहं संस्कृतप्रचारं कुर्मः। कः अर्थः? एकैकगृहं गच्छामः, कृपया संस्कृतं पठतु, आगच्छतु इति वदामः। एवं क्रमेण यदस्ति तस्य नाम वीप्सा। एक विरामः अपि नास्ति, पुनः पुनः प्रतिगुरुवासरम् अभ्यासवर्गः अस्ति, प्रति बुधवासरम् अभ्यासवर्गः अस्ति, प्रति रविवासरम् अध्ययनवर्गः अस्ति कोविदस्य। एवं प्रति इति प्रयोगः, अस्य नाम वीप्सार्थकः इति। प्रति इति एकं पदं, गृह इति उत्तरपदं, प्रति इति पूर्वपदम् अव्ययपदमेव। अत्र विग्रहवाक्यं कथं वदामः? गृहं गृहं प्रति
समानं प्रतिदिनम् इति चिन्तयतु, दिनं दिनं प्रति इति वदामः, अथवा दिने दिने, गृहे गृहे, एवमपि अर्थः भवितुम् अर्हति। किन्तु विग्रहवाक्यं गृहं गृहं प्रति इति वदामः। अत्र स्वपद विग्रहः इत्युक्ते समासे यद् पदं प्रति इति तद् पदं विग्रहवाक्ये अपि तथैव आगच्छति। अन्य उदाहरणेषु पश्यामः चेत् अश्वपद विग्रहः भवति, भिन्न अर्थलेखनसमये अन्य पदस्य उपयोगः भवति। यदपि अधिकविषयः चेत् चिन्ता मास्तु, त्यजतु। अस्तु, गृहं गृहं प्रति, प्रतिगृहं वीप्सार्थकः इति नाम सर्वं समासपुस्तके अस्ति, अतः उपयोगं करोमि। नाम कष्टकरम् अस्ति चेत् त्यजतु, चिन्ता मास्तु। विषय अवगमनमेव मुख्यम्। वाक्य उदाहरणं, वयं प्रतिगृहं संस्कृतं वदामः। प्रतिगृहम् इत्युक्ते कः अर्थः? वयं गृहे गृहे संस्कृतं वदामः, अथवा गृहं गृहं प्रति संस्कृतं वदामः। एवम् इति एतावत् षड्विधाः अव्ययीभावसमासाः दृष्टाः। एकवारं पुनरपि द्रष्टव्यं भवति चेत् वयं वेगेन तद् दृष्ट्वा अग्रे गच्छामः। समीपार्थकः उदाहरणमात्रं स्मरामः, उपकृष्णं। सप्तम्यर्थकः अध्यासन्दम्। अभावार्थकः निर्मक्षिकं नास्ति इत्यर्थः। अनतिक्रमणार्थकः यथाशक्ति। योग्यतार्थकः अनुचिन्तनम्। दीप्सार्थकः प्रतिगृहम्। एतद् समानक्रमेण एव पुस्तके अपि दत्तमस्ति, कोविदपुस्तके। अतः चिन्ता मास्तु, केवलं नाम एकम् अधिकम् अहं दत्तवान् अस्मि, किञ्चित् वाक्य उदाहरणमपि दत्तवान् अस्मि, अन्यत् किमपि नास्ति। सरलविषयः एव एषः। अतः अव्ययीभावसमासः इति समाप्तः। एतावत् पर्यन्तं वयं प्रायः समासस्य सम्पूर्ण अवलोकनं कृतवन्तः। अवलोकनम् एकवारं दर्शनम् अभवत्। एतदेव समासवस्तु, विषयवस्तु। समासः इति चेत् एवम् एवम् इति वयं दृष्टवन्तः। इतः परं वयं समासस्य भिन्न भिन्न प्रयोगदृष्ट्या भिन्न भिन्न रीत्या वयं पश्यामः। समासस्य मूलतत्त्वं वयं पठितवन्तः एतावत्पर्यन्तम्। अस्तु, इदानीम् अस्तु तर्हि वयम् इदानीम् अग्रिम गत वर्गे वयम् अलङ्कारविषये किञ्चित् पठितवन्तः। शब्दालङ्कारः, अर्थालङ्कारः इति। शब्दालङ्कारे वयं छेकानुप्रासं, वृत्त्यनुप्रासं, यमकं च पठितवन्तः। तत्र यमके एकः श्लोकः आगतः, तदहम् अग्रे पाठयामि इति उक्तवान् गतसप्ताहे। अभ्यासवर्गे न भवत्, अत्र पाठयामः। यमकालङ्कारस्य विषयः एवं भवति, व्यञ्जनाक्षराणि समानक्रमेण पुनः भिन्न अर्थे आगच्छन्ति। यमकालङ्कारस्य केवल शब्दालङ्कारः न, यमकालङ्कारस्य यमकम् इति अस्ति, तस्य विवरणमेव। व्यञ्जनाक्षराणि समानक्रमेण पुनः पुनः आगच्छन्ति, भिन्न अर्थे अपि आगच्छन्ति। अर्थः समानः न भवति, भिन्न अर्थे, तदा एव यमकम्। पुनः पुनः आगच्छन्ति चेत् तस्य नाम वृत्त्यनुप्रासः इत्येव वक्तुं शक्यते। तत्र भिन्न अर्थः भवति चेदेव यमकम् इति वदामः। उदाहरणम्, एकः श्लोकः अस्ति, प्रसिद्धः श्लोकः। अहं श्लोकम् उच्चारयामि। शारदा शारदां भोजवदना वदनाम्बुजे, सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रिया। एषः श्लोकः पूर्णतः नास्ति पुस्तके, अतः पाठयितुम् इष्टवान्। अत्र शब्दार्थः कः इति पश्यामः चेत् वयं श्लोकार्थम् अवगच्छामः। शारदा, प्रथमशारदा कः अर्थः? शारदाम्बा, सरस्वत्याः परं नाम इति वदन्ति। शृङ्गेरी नगरे अस्ति, काश्मीरे अस्ति शारदाम्बा, विद्यायाः अधिपति शारदाम्बा।
शारदाम्भोजवदना इति एकं समस्तपदं तत्र कः अर्थः शारद शरत्कालस्य इदं शारदम् इति तत्र सम्बन्धार्थक तद्धिदान्तं भवति प्रथमम् अम्भोजम् अम्भः चेत् जलम् अम्भोजं जलजं जलजं च कमलं वदन मुख इत्यर्थः अतः शारदाम्भोजवदना इत्यस्य कः अर्थः शरत्काले उत्पन्न कमलमुखी शरत्काले एकं कमलम् उत्पन्नं भवति बहु सुन्दरं भवति तादृशमुखम् अस्ति शारदाम्बायाः अतः तस्याः एव विशेषः शारदाम्भोजवदना शारदा शरत्काल कमलपुष्पसमानमुखम् अस्ति इति शारदाम्बा इति अर्थः अग्रे किमस्ति वदनाम्बुजे सप्तमी अम्बुजम् अम्बुजे सप्तमी वदनाम्बुजं चेत् कः अर्थः वदनं मुखम् अम्बुजं कमलं मुखकमले मुखकमलं मुखमेव कमलं मुखकमलम् अवधारणार्थकः विद्याधनम् इव वयं समासं पठितवन्तः सर्वं समासविषयः अपि अत्र अस्ति मुखकमले पूर्वतने मुख इति शब्दे कः अर्थः तत्र उद्युक्तः नेत्र नासिका कपोलसहितमुखम् इदानीं वदनाम्बुजे इति यदुक्तं तदानीं वदन्ति चेत् किं सम्भाषणार्थं यदस्ति वदनं मुखं तमिळ् भाषया वाय् इति वदति संस्कृते तदपि वदनमेव तमिळ् भाषया मुगम् इति वदति तदपि संस्कृते मुखमेव मुखं वदनं सर्वं पर्यायपदम् मुगं तमिळ् सोल्றதுக்கும் वाय् तमिळ् सोल्றதுக்கும் संस्कृते समानपदमेव मुखम् मुखे मुखम् अस्ति मुखத்தில் वाय् இருக்கிறது मुखे मुखम् अस्ति वक्तुं शक्यते संस्कृते तस्य भिन्न भिन्न पर्यायपदानि सन्ति किं किं मुखं वदनम् आननम् एवं बहूनि पदानि अत्र वदनपदस्य प्रयोगः कृतः स्थानद्वयेपि समानमेव वदना वदनाम्बुजे प्रथमवदना मुखम् अम्बायाः नेत्र नासिका सहित मुखम् द्वितीय वदनमिति चेत् सम्भाषणार्थं यद् मुखमस्ति वा इति तमिळ् भाषया तद् वदन वदनाम्बुजं मुखकमलं मुखकमले इति अस्माकं मुखे अग्रे आगच्छति वदनाम्बुजे सर्वदा सर्वदा इति कः अर्थः सदा सर्वकालेषु सर्वदा सदा सर्वकालम् इति वदामः तमिळ् भाषया सर्वदा सर्वकालेषु पुनरेकवारं सर्वदा आगतं तत्र कः अर्थः सर्वं ददाति इति सर्वदा यथा वरं ददाति इति वरदः शास्त्रं जानाति इति शास्त्रज्ञः गतिसमासः इति वयं पठितवन्तः एवम् अत्र गतिसमासः अस्ति सर्वं ददाति अम्बा शारदाम्बा किं किं न ददाति विद्यामेव ददाति किल सर्वं कुत्र ददाति विद्यां ददाति विद्याद्वारा धनं ददाति विद्याद्वारा भोजनं ददाति तद्वारा कुटुम्बं सौख्यं सर्वं ददाति अतः सर्वदा प्रथम सर्वदा सर्वकालसूचकं द्वितीय सर्वदा सर्वं ददाति स्त्रीलिङ्गे सर्वदा सर्वदः पुल्लिङ्गं सर्वदा स्त्रीलिङ्गं कलियुग वरदः स्कन्दः एवं वयं तमिळ् भाषया वदामः वरं ददाति वरदः सरस्वती नमस्तुभ्यं वरदे कामरूपिणि वरदे संबोधनं वरदा एवं सर्वदा सर्वं ददाति अस्माकं सर्वेषाम् अस्माकं मम आवयोः अस्माकं सर्वेषां षष्ठी विभक्तिः बहु सरलपदमेव अनन्तरं सन्निधिम् इति पदमस्ति सन्निधिं तत् निधि सन्निधि ज्ञानम् इत्यर्थः अम्बा शारदाम्बा एकां निधिं ददाति एकं निधिं ददाति कः निधिः सन्निधिः सत् निधिः सत् सन्निधि इति सन्धिः अभवत् उत्तमनिधिः इत्युक्ते ज्ञानम् इत्यर्थः सन्निधिं किं करोति अम्बा सन्निधिं क्रियात् द्वितीय एकसन्निधिः अस्ति तत्र कः अर्थः समीपस्थम् वयं मन्दिरं गच्छामः तत्र लिखितं भवति अम्बा सन्निधिः शिव सन्निधिः सुब्रह्मण्य सन्निधिः कः अर्थः सान्निध्यं समीपे अस्ति भगवान् तत्र भगवान् सर्वत्र अस्ति तर्हि किमर्थं मन्दिरं गच्छामः इति केचन महामूर्खपुरुषाः पृच्छन्ति स्पष्टं संस्कृतम् अवगच्छति चेत् अर्थं
वयम् अवगच्छामः तत्र ईश्वरस्य सान्निध्यमस्ति, समीपमस्ति, सर्वत्र अस्ति, किन्तु तत्र आङ्ग्लभाषया वदामः चेत् ரீச்சபிள் अस्ति. நெட்வொர்க் தான் எல்லா இடத்துலயும் இருக்குதேப்பா அப்படின்னா எல்லா இடத்துலயும் இருக்குன்னு எல்லா இடத்துலயும் இருக்கானா? சில இடத்துல ரீச்சபிள் இல்ல. என்ன காரணம்? அடைச்சு வச்சிருக்கான் அப்படி குருமா. அப்படி சில இடத்துல சரளமா அப்படி இருக்கு. அதுக்கு அந்த இடத்துல நெட்வொர்க் நாஸ்தி அர்த்தம். நம்மளுடைய போன் கெப்பாசிட்டி எடுக்க முடியல. அந்த மாதிரி சந்நிதி. சரி, அத்த விஷயாக சந்நிதி சேத் சமீபம் கரோதி. சந்நிதி ஞானம், சந்நிதிம் கிரியா சமீபம் கரோதி इत्युक्ते अस्माकं समीपम् आनयति. किं ज्ञानम् आनय, ज्ञानं ददाति इति तात्पर्यं. क्रियाद्, क्रियाद् इति पदं करोतु इति अर्थः. आशीर्लिङ्ग्, लिङ्ग् लिङ्ग्लकारः विधिलिङ्ग्लकारः एकमस्ति, आशीर्लिङ्ग् एकमस्ति. क्रियात् इति आगच्छति रूपम्. एवं तर्हि कः अर्थः अत्र? शारदाम्भोजवदना शारदा इति शरत्काल उत्पन्न कमलमुखी शारदाम्बा अस्माकं वदनाम्बुजे, अस्माकं मुखकमले सन्निधिं ज्ञानं, सन्निधिं क्रियात्. किं क्रियात्? समीपं स्थापयतु. कदा? सर्वदा. एवम् अर्थः. तर्हि सर्वदा शारदा, सर्वं ददाति इति शारदा, सर्वदा शारदाम्भोजवदना शारदा अस्माकं वदनाम्बुजे सर्वदा सन्निधिं सन्निधिं क्रियात् इति एक आशीर्वचनं करोति श्लोककर्ता. बहु सुन्दरः श्लोकः. अत्र पश्यतु, शारदा शारदा इति द्विवारं, वदना वदना इति द्विवारं, सर्वदा सर्वदा इति द्विवारं, सन्निधिं सन्निधिम् इति द्विवारं, किन्तु भिन्न भिन्न अर्थः. एतत् एकं यमकम् इति वदामः. यमकस्य उत्तम उदाहरणम् एतत् इति वदामः. एक अलङ्कारविषये पाठः. इदानीं वयम् अग्रे गच्छामः. शब्दालङ्कारात् परं वयं सुभाषितं पश्यामः. अधमा धनमिच्छन्ति इति द्वितीयं सुभाषितम्. अधमा धनमिच्छन्ति धनमानौ च मध्यमाः, उत्तमा मानमिच्छन्ति मानो हि महतां धनम् इति एतत् द्वादशं सुभाषितं कोविदपाठे. त्रिविधजनाः, उत्तमाः, मध्यमाः, अधमाः इति. अधमाः इति ये सन्ति तेषां विषये प्रथमं वदति. अधमाः किं कुर्वन्ति इति. अधमाः धनमिच्छन्ति, धनार्थं मानमपि ते त्यक्तुं सिद्धाः भवन्ति. ते अधमाः जनाः. केचन नीचजनाः, नीच इति चेत् स्वभावेन नीचजनाः. अधिकाः कीदृशाः? मध्यमाः भवन्ति. तत्र अधिकाः इति न दत्तं, वयम् ऊहां कर्तुं शक्नुमः. धनमानौ च मध्यमाः, मध्यमाः धनमानौ च इच्छन्ति. धनमानौ इच्छन्ति, धनमपि इच्छन्ति, मानम् अपि इच्छन्ति. मानशब्दः पुल्लिङ्गः, अतः धनमानौ इति इतरेतरद्वन्द्वे तत्र द्वितीयाविभक्तिरूपमपि एवमेव भवति. प्रथमा द्वितीया द्वयमपि धनमानौ इत्येव भवति. धनमपि इच्छन्ति, मानमपि इच्छन्ति मध्यमजनाः. इत्युक्ते मानः मुख्यः, धनमपि मुख्यम्. उत्तमाः कीदृशाः भवन्ति? उत्तमाः मानमिच्छन्ति. इच्छन्ति तेन किं भवति चेत् तेषां धनं तदेव. मानो हि महतां धनं. हि यतः महतां महाजनानां धनं मानः एव. तेषां धनं मानः एव. तादृशजनाः सन्ति वा? विरलतया आगच्छन्ति लोके. अधिकाः, अत्यधिकाः न, किन्तु सन्ति. ஒண்ணும் வாழ்க்கை பெற்ற போதிலும் அச்சமில்லை, அச்சமில்லை, அச்சம் என்பதில்லை. அப்புறம் அச்சம் இது விஷயः मानः इति सम्बन्धः अपि अस्ति किल. कथमपि जीवनीयम् इति आसीत् भारतीयानां जीवनं तदा. ब्रिटिश् जनाः शासने अपि तत्रापि उद्योगं करोमि, अहं भोजनं करोमि, मम तदेव मुख्यम् इति जनाः. मध्यमजनाः धनमानं च किञ्चित् विरोधमपि कुर्वन्ति, धनसम्पादनं स्वजीवनमपि पश्यन्ति. किन्तु भारतीयसदृशजनाः मरणमेव भवतु, भोजनं विना मरणं भवतु, तथापि अहम् एवं न जीवामि, मम मानः मुख्यः, मम स्वराज्यम् आवश्यकम् इति तिलकादयः, भारतीयाः इत्यादयः महामहाजनाः कार्यं कृतवन्तः. अत्र पदविभागः बहु सरलः, अहम् अधिकं न विवृणोमि, पुस्तके पश्यामः. सन्धिविषये पश्यामः चेत् अधमाः धनम्, अधमा धनं, तत्र विसर्गस्य लोपः. धनम् इच्छन्ति, धनमिच्छन्ति, अत्र सन्धिः नास्ति, स्वाभाविकः संयोगः.
उत्तमाः मानमिच्छन्ति द्वितीयपङ्क्तोऽपि उत्तमा मानम् इति विसर्गसन्धिः तत्र लोपः। एवमेव मानो हि तत्र मानः हि मानो हि तत्र विसर्गसन्धिः उत्वं गुणः इति अस्ति। पुनः मानमिच्छन्ति तत्र स्वाभाविक संयोगः सन्धिः नास्ति तदपि अस्ति। एकस्थाने महतां धनम् इति एकस्थाने अनुस्वारसन्धिः अपि अस्ति। एवं विषयाः। इदानीम् अन्वयक्रमविषयं प्रति शीघ्रं गच्छामः। इदानीं पुस्तकसङ्ख्या 5 पुस्तकसङ्ख्या 5 अन्वयक्रमे प्रथमः श्लोकः पञ्चमपुस्तके पुटसङ्ख्या भवति 7 इति। पुस्तकसङ्ख्या 5 पुटसङ्ख्या 7। अत्रत्य श्लोकमहम् उच्चारयामि, अनूच्चारणं कर्तुं प्रयत्नं कुर्मः। तमार्यगृह्यं निगृहीतधेनुः मनुष्यवाचा मनुवंशकेतुम् विस्माययन् विस्मितमात्मवृत्तौ सिंहोरुसत्वं निजगादसिंहः। एतत् अन्वयक्रमे अष्टमम्। पुस्तके वयं पूर्वं 7 श्लोकान् दृष्टवन्तः। अष्टमः श्लोकः एषः अन्वयक्रमे कोविदपुस्तके। अत्र पदविभागः कः पुस्तके अपि अस्ति, दर्शिकायामपि अस्ति। वयं दर्शिकामेव पश्यामः, पुस्तकम् अनन्तरं द्रष्टुं शक्नुमः। तमार्यगृह्य मध्ये तम् आर्यगृह्यं निगृहीतधेनुः एकं पदं समस्तपदं, मनुष्यवाचा एकं समस्तपदं, मनुवंशकेतुम् एकं समस्तपदं, विस्माययन् एकपदं, विस्मितमात्मवृत्तौ तत्र पदद्वयमस्ति। विस्मितम् आत्मवृत्तौ तत्र स्वाभाविकः संयोगः। सिंहोरुसत्वम् एकं समस्तपदं, निजगाद एकपदं, सिंहः एकपदम्। एवं 11 पदानि सन्ति अस्मिन् श्लोके। पदविभागः अभवत्। पदपरिचयः प्रथमपदं तम्। वयं जानीमः दकारान्तः पुल्लिङ्गः तत्शब्दः। द्वितीया विभक्तिः एकवचनं सर्वनामशब्दः एषः तम्। सः तौ ते तम्। द्वितीयं पदम् आर्यगृह्यं रामम् इव। अतः अकारान्तः पुल्लिङ्गः आर्यगृह्यशब्दः। द्वितीया विभक्तिः एकवचनं रामवत्। निगृहीतधेनुः धेनु इति अस्ति इति कारणेन उकारान्तशब्दः उकारान्तः। निगृहीतधेनुः इति तत्र अस्ति इति कारणेन बहुव्रीहिसमासः अत्र अस्ति। वयं जानीमः बहुव्रीहिसमासः पुल्लिङ्गे अपि भवति, स्त्रीलिङ्गे अपि भवति, नपुंसकलिङ्गे अपि भवितुमर्हति। किन्तु अत्र नपुंसकलिङ्गं नास्ति। कारणं किं? विसर्गः अस्ति किल। नपुंसकलिङ्गे विसर्गः न भवति। मधु मधुनि मधूनि उकारान्तशब्दे विसर्गः न भवति। धेनुः अपि विसर्गः भवति, गुरुः तत्रापि विसर्गः भवति। अतः अत्र पुल्लिङ्गं वा स्त्रीलिङ्गं वा स्पष्टं नास्ति। उकारान्तः पुल्लिङ्गः अथवा स्त्रीलिङ्गः। निगृहीतधेनुशब्दः प्रथमाविभक्तिः एकवचनं। पुल्लिङ्गं चेत् गुरुवत्, स्त्रीलिङ्गं चेत् धेनुवत्। मनुष्यवाचा अग्रिमपदं। वाच् शब्दः चकारान्तः स्त्रीलिङ्गः। अत्र मनुष्यवाच् शब्दः तृतीया विभक्तिः एकवचनं। वाच् शब्दः वाच् शब्दवतेव किं वदामः? अस्माकं पुस्तके वयं हलन्तशब्दस्य पठनं कृतवन्तः। कथं? पठत् शब्दः इति वयं शिक्षापाठे पठितवन्तः किल। पठन् पठन्तौ पठन्तः, पठन्तं पठन्तौ पठतः। तद् विभक्तिद्वयं त्यजामः, तद् भिन्नं भवति। तृतीयातः आरभ्य सप्तमी पर्यन्तं वाच् शब्दः पठत् शब्दः मरुशब्दः सर्वहलन्तशब्दाः समानाः। अतः अहं पठत् इव इति लिखितवान्। वस्तुतः वाच् शब्दः पठत् शब्दः इव नास्ति। वाच् शब्दः वाच् शब्दवतेव। एतत् सर्वं हलन्तम् इति वदामः। हलन्तम् इत्येतत् किं? व्यञ्जनान्तं। पठत् मध्ये किमस्ति अन्तिमे? इत्। व्यञ्जनान्तं। राम मध्ये अ अस्ति अकारान्तम्। अत्र तकारान्तं किल। तकारान्तं चकारान्तम् एतत् सर्वं
हलन्तमिति वदामः। हलन्तशब्दस्य पठनं वयं शिक्षायां पठत् शब्दरूपेण कृतवन्तः। तत्र तृतीया विभक्तितः सप्तमी विभक्तिपर्यन्तं सर्वत्र समानं। सकारान्त शकारान्त मकारान्त यत्किमपि हलन्तं भवति। प्रथमा विभक्तिः द्वितीया विभक्तिः भिन्नं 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 भवति। तत् त्यजामः। इदानीम् अत्र वाचा तृतीया विभक्तिः किल, अतः पठत् पठता, वाच् वाचा, तावदेव बहु सरलं, कष्टं किमपि न। मनुष्यवाचा। मनुवंशकेतुम् अग्रिमपदम्। मनुवंशकेतुम् केतुशब्दः अतः उकारान्तः पुल्लिङ्गः मनुवंशकेतुशब्दः द्वितीया विभक्तिः एकवचनम्। गुरुम् इव गुरुवत् अत्र विस्माययन् तकारान्त पठन् लिखन् एवम् एतत् शतृप्रत्ययपदम्। विस्माययति इति एकं क्रियापदम्। वसुधा निजन्तं स्वयं विस्मितः तं विस्माययति इति अत्र निजन्तं निजन्तस्य शतृप्रत्ययः। पठति पाठयति पाठयन् समानं। विस्मयं प्राप्नोति विस्मयं कारयति विस्माययति विस्माययन्। तकारान्तः पुल्लिङ्गः विस्माययत् शब्दः प्रथमा विभक्तिः एकवचनं। पठत् इव विस्मितं बहु सरलं। रामवत् अकारान्तः पुल्लिङ्गः विस्मितशब्दः द्वितीया विभक्तिः एकवचनम्। आत्मवृत्तौ मतौ मत्या मतौ तथा स्त्रीलिङ्गमेव। वृत्तिशब्दः स्त्रीलिङ्गम्। इकारान्तः स्त्रीलिङ्गः आत्मवृत्तिशब्दः मतिवत्। सप्तमी विभक्तिः एकवचनम्। सिंहोरुसत्वम् अकारान्तः पुल्लिङ्गः सिंहोरुसत्वशब्दः द्वितीया विभक्तिः एकवचनम्। अत्रापि रामवत्। निजगाद एकं क्रियापदम् भूतकालार्थकः प्रथमपुरुषः एकवचनं। पपाठ लेख एवं लिट्लकारः इति वदामः। सामान्यं रघुवंशे अधिकतया लिट्लकारस्य प्रयोगः कृतः। अग्रिमपदं सिंहः सरलं पदम्। अकारान्तः पुल्लिङ्गः सिंहशब्दः प्रथमाविभक्तिः एकवचनं रामवत्। पदपरिचयः समाप्तः। अनन्तरं वर्गीकरणम्। लिङ्गविभक्तिवचनानुसारं वयं वर्गीकुर्मः, गणे स्थापयामः। प्रथमं किं पदं तम् इति पदं। तद् किमस्ति लिङ्गविभक्तिवचनमेव द्रष्टव्यतः पुल्लिङ्ग द्वितीया एकवचनमेव। अग्रिमपदम् आर्यगृह्यं तदपि पुल्लिङ्ग द्वितीया एकवचनम् अतः अत्र भवति। अग्रिमपदं निगृहीतधेनुः। लिङ्गं पुल्लिङ्गं वा स्त्रीलिङ्गं वा इति अस्पष्टं, किन्तु किमस्ति विभक्तिः स्पष्टा। प्रथमा विभक्तिः इति विषये अत्र स्पष्टता अस्ति। एकवचनम् इत्यपि स्पष्टता अस्ति। अतः वयं गणं कथं कुर्मः? पुल्लिङ्गं स्त्रीलिङ्गं द्वयमपि स्थापयामः। प्रथमा विभक्तिः एकवचनम् इति कुर्मः। निगृहीतधेनुः। अग्रे मनुष्यवाचा। मनुष्यवाचा स्त्रीलिङ्गं तृतीया एकवचनमतः पृथक् गणे भवति। मनुवंशकेतुम् अत्रापि पुल्लिङ्गं द्वितीया एकवचनमतः अत्र गणे तम् आरिगृहं तत्रैव मनुवंशकेतुं योजयामः। विस्माययन् स्पष्टं पुल्लिङ्गं प्रथमा एकवचनम् अतः अत्र पुल्लिङ्गस्त्रीलिङ्गद्वयमपि भवितुम् अर्हति इति कारणेन नूतनगणमेकं स्थापयामः। विस्मायन् पुल्लिङ्ग प्रथमा एकम्। विस्मितं पुल्लिङ्ग द्वितीया एकवचनम् अत्र चतुर्थपदरूपेण योजयामः। आत्मवृत्तौ स्त्रीलिङ्गं सप्तमी एकवचनं नूतनगणः स्त्रीलिङ्गं सप्तमी एकवचनं। सिंहोरुसत्वं पूर्ववतेव द्वितीया एकवचनं पुल्लिङ्गस्य द्वितीया एकवचनम् अतः अत्र पञ्चपदानि तम् आरिगृह्यम् अनुवंशकेतुं विस्मितं सिंहोरुसत्वं सर्वमपि पुल्लिङ्गं द्वितीया विभक्तिः एकवचनं। निजगाद क्रियापदं। सिंहः पुल्लिङ्ग प्रथमा एकवचनम् अत्र विस्मायेन अपि अस्ति सिंहः अपि अस्ति। तर्हि मनुष्यवाचा पृथक्, आत्मवृत्तौ पृथक्, क्रियापदं पृथक्।
विस्मायन् सिंहः परस्परसम्बन्धः भवितुम् अर्हति। एवमेव निगृहीतधेनुः पुल्लिङ्गं चेत् विस्मायन् सिंहः इति पदद्वयस्यापि सम्बन्धः भवितुम् अर्हति। एवमेव तम् आर्यगृह्यं मनुवंशकेतुं विस्मितं सिंहोर्सतं सर्वमपि पञ्चपदानि अपि कदाचित् परस्परविशेषणविशेष्यरूपेण भवितुम् अर्हन्ति। तद् अवगन्तुमेव वयम् एवं वर्गीकरणं कुर्मः। प्रथमं किं करणीयं, क्रियापदं स्वीकरणीयम्, अनन्तरं प्रश्नः प्रष्टव्यः, सर्वमस्ति। ततः पूर्वं पदार्थः ज्ञातव्यः। तद् वयम् इदानीम् अवगच्छामः। अनन्तरम् अन्ये विषये चिन्तयामः। पदार्थः तम्, अत्र श्लोके तं दिलीपम् आर्यगृह्यम्, आर्यजनाः ग्रहीतुम् इच्छन्ति इति एकः। अत्र गृह इति दोषः, ग्र इति भवितव्यं, ग्रहीतुम् इच्छन्ति इति एकः। इत्युक्ते आर्यजनाः चेत् कः अर्थः? सज्जनाः इति अर्थः। गृहीतुं प्राप्तुम् इच्छन्ति इति एकः। सर्वे सज्जनाः किम् इच्छन्ति? एतं प्राप्तुम् इच्छन्ति, एषः समीपे भवतु, तस्य सम्बन्धम् इच्छामि इति चिन्तयन्ति। अतः आर्यगृह्यः सः सज्जन इच्छाविषयः सः अस्ति। सज्जनानाम् इच्छा एषः प्राप्तव्यः, एषः मित्ररूपेण वा नायकरूपेण वा प्राप्तव्यः इति इच्छन्ति, आर्यगृह्यः। निगृहीतधेनुः, यः धेनुं गृहीतवान् सः सिंहः। वयं जानीमः, एवम् आगच्छति चेदेव अन्यपदार्थप्रधानः बहुव्रीहिसमासः इति। अत्र निगृहीतधेनुः, यः धेनुं गृहीतवान् सः इत्यर्थः। मनुष्यवाचा, मनुष्यध्वनिना, वाक् अत्र ध्वनि इत्यर्थः। मनुष्यशब्दः अस्ति किल, सम्भाषणं कुर्मः, मनुष्यभाषया इत्यर्थः। मनुवंशकेतुं, मनुकुलकेतुं भूषणम् इति वदन्ति। एतस्य तात्पर्यं मनुकुलश्रेष्ठः एषः, मनुकुलश्रेष्ठं द्वितीयः। विस्माययन्, विस्मयशब्दः आश्चर्यवाचकः, आश्चर्यम् इत्यर्थः विस्मय। विस्माययन् आश्चर्यं जनयन्, आश्चर्यस्य उत्पत्तिं कुर्वन् इति अर्थः विस्माययन्। विस्मितं, विस्मितः चेत् आश्चर्यचकितः, द्वितीयविभक्ति, अतः आश्चर्यचकितम्, आश्चर्येण स्तब्धः, चकितः, एवं प्रयोगः। आत्मवृत्तौ, आत्म स्ववृत्तिः, वृत्ति इति चेत् यद् अभवत् तद् किमपि कार्यम् अभवत् तद् कार्यं, स्वस्य यद् अभवत्, अत्र वृत्तौ इति सप्तमी अस्ति, अतः तस्मिन् विषये किमपि, स्वस्य यद् अभवत् तस्मिन् विषये। अत्र वयं सन्दर्भम् अवगच्छामः चेत् पदार्थं सम्यक् अवगच्छामः। कः सन्दर्भः इति चेत् अहम् अत्र एवमेव पदार्थं स्थगयित्वा किञ्चित् सन्दर्भं विवृणोमि, अनन्तरम् अग्रे गच्छामि। इदानीं वयं कथां स्मरामः। धेनुः किं कृतवती? नन्दिनीधेनुः किमपि एतस्य आत्मानुचरस्य भावं ज्ञातुं सा गुहां प्रविष्टवती, हिमालयगुहां प्रविष्टवती। सः अपि पृष्ठतः गतवान्। तदनन्तरं किम् अभवत् इति विषये किञ्चित् कार्याणि उक्तानि अत्र न सन्ति। तत्र गतवत्सरे दृष्टवन्तः, एकं श्लोकं गतवत्सरे दृष्टवन्तः। किम् इति? एवमेकः सिंहः आक्रमणं कृतवान् इति पर्यन्तं वयं ज्ञातवन्तः। सिंहस्य वधार्थं, वधाय शरं सः उद्धर्तुम् इष्टवान्। सः शरं, बाणं स्वीकर्तुं हस्तं स्थापितवान् इति वयं जानीमः। अनन्तरम् एकः विषयः अभवत्, तद् कोपितपुस्तके नास्ति, किन्तु वयं परिचयपाठे पठितवन्तः। किम् अभवत्? सः बाणस्य उपरि हस्तं स्थापितवान्, हस्तः स्तब्धः, निन्नु पोच्चु कै अपडी अम्ब एडुक्क मुडियाम। किं भवति? एवं चेत् आश्चर्यं भवति। इदु आत्मवृत्तौ स्वस्य यद् अभवत्, हस्तः एवं स्तब्धः किल, तस्मिन् विषये आश्चर्यं भवति। कथं मम हस्तः एवमेव तिष्ठति इति आश्चर्यम् अनुभवन् अस्ति एषः। स्वस्य यद् अभवत् तस्मिन् विषये आत्मवृत्तौ इति अत्र शब्दार्थः। सिंहोरुसत्वम्, उरुसत्वम्, उरु इति चेत् बलं, सत्वम् चेत् बलम्, उरु चेत् बहु। सिंहोरुसत्वं चेत् सिंहः इव महाबलवान्, द्वितीयविभक्त्याम् अस्ति। अतः तं, सिंह इव यः महाबलवान् अस्ति, तम् इति द्वितीयविभक्ति। सिंहोरुसत्वम्,
निजगाद। निजगाद शब्दस्य कः अर्थः? उक्तवान्, गदति, निगदति, सर्वं वदति इत्यर्थः। निजगाद उक्तवान्। सिंहः, सिंहः चेत् सिंहः एव। अत्र श्लोके कः अर्थः? नन्दिनीं गृहीतवान् किल एकसिंहः, सः सिंहः इति अत्र अर्थः। सिंहः नन्दिनीं गृहीतवान् सिंहः इति वयं पदार्थं स्वीकुर्मः। पदार्थं चेत् सन्दर्भानुसारपदार्थः तावदेव। अस्तु, अत्र श्लोके मुख्यविषयः कः, मुख्यवाक्यं किम् इति चेत् सिंहः निजगाद। निजगाद चेत् उक्तवान्। कः निजगाद? सिंहः निजगाद। प्रथमाविभक्ति निजगाद, सिंहः उक्तवान्। सिंहः किम् उक्तवान् तद् अत्र न उक्तम्, अग्रिमश्लोके एव आगच्छति। सिंहः कम् उक्तवान्? वदति क्रियापदस्य विषयमपि द्वितीयाविभक्त्यां वयं वदामः। यः शृणोति सः अपि द्वितीयाविभक्त्यां भवति। उदाहरणं किम्? अध्यापकः पाठं वदति। कं वदति? बालकं वदति। अध्यापकः पाठं बालकं वदति, एवं संस्कृते प्रयोगः। बालकस्य समीपं वदति इति अर्थः। तमिळ्भाषायां वयं वदामः, संस्कृते तत्रापि द्वितीया विभक्ति। अतः अत्र सिंहः निजगाद उक्तवान्। कम् उक्तवान्? तम् उक्तवान्, तं दिलीपम् उक्तवान्। दिलीपस्य समीपे सम्भाषणं कृतवान् इत्यर्थः। सिंहः तं निजगाद। कथं निजगाद सिंहः? सिंहः कथं सम्भाषणं करोति चेत् मनुष्यवाचा निजगाद। सिंहः मनुष्यवाचा सम्भाषणं कृतवान्, मनुष्यध्वनिना सम्भाषणं कृतवान् इति वयम् अर्थं स्वीकर्तुं शक्नुमः। मूलविषयः अत्र एवमेव अस्ति। इतोपि कतिचन कार्याणि अपि सन्ति। वस्तुतः सिंहः तं निजगाद अपि पर्याप्तं, मनुष्यवाचा अपि अधिकमेव। सिंहः तं निजगाद। सिंहः दिलीपम् एवम् उक्तवान्, अग्रिमश्लोकविषयम् उक्तवान् इत्येव मूलविषयः, मुख्यवाक्यं तावदेव अस्ति। किन्तु कीदृशः सिंहः, कीदृशं दिलीपं निजगाद इति विवरणम्। तथा वयं पुस्तकस्थम् अन्वयरचनां वयं ज्ञातुं शक्नुमः। तथा अन्वयः एवं प्राप्तः भवति। निगृहीतधेनुः सिंहः। निगृहीतधेनुः इत्येतत् पूर्वमेव उक्तं, यः धेनुं गृहीतवान् सः सिंहः। निगृहीतधेनुः सिंहः। कीदृशं तं निजगाद चेत् सिंहोदसत्त्वं। सिंह इव बलवान् अस्ति दिलीपः, तं दिलीपं। पुनः कीदृशं? मनुवंशकेतुं, मनुकुलभूषणं, मनुकुलश्रेष्ठं दिलीपं। पुनः आर्यगृहं, गृहं न आर्यगृह्यम् इति भविते, अत्र दोषः अस्ति। आर्यगृह्यम्, उत्तमजनानां प्राप्ति भवतु इति इच्छा अस्ति। तादृशः एकः पुरुषः एषः दिलीपः, तादृश आर्यगृह्यम्, आर्याणां गृह्यः। पुनः आत्मवृत्तौ विस्मितं तम्। आत्मवृत्तौ इति चेत् कः अर्थः? पूर्वमेव उक्तं, बाणः अस्ति पृष्ठतः, तूणीरे अस्ति, बाणं स्वीकर्तुं हस्तं सः स्थापितवान्, हस्तः स्तब्धः। तद् कथं भवति इति आश्चर्यम् अस्ति। स्वस्य हस्तः स्तब्धः, आत्मवृत्तिः एषः एव, स्वस्य हस्तः स्तब्धः। तस्मिन् विषये आत्मवृत्तौ विस्मितः सः दिलीपः तं मनुष्यवाचा विस्मायेन निजगाद। मनुष्यध्वनिना इतोपि आश्चर्यकरं कारयति सिंहः। अतः अन्वयार्थः कथं भवति? एषा धेनुं गृहीतवान् किल सिंहः, सः सिंहवत् महाबलवन्तं मनुकुलश्रेष्ठं सज्जनैः गृहीतुम्, अत्रापि गृहीतुं न, ग्रहीतुं योग्यं स्वस्य यद् अभवत् तस्मिन् विषये आश्चर्यचकितं दिलीपं मनुष्यध्वनिना। सिंहः मनुष्यध्वनिना सम्भाषणं करोति किं भवति? पुनः इतोपि आश्चर्यचकितं कारयति सिंहः। पूर्वमेव स्वस्य हस्तः स्तब्धः इति विस्मितः दिलीपः, तस्य इतोपि विस्मय आश्चर्यविषयकः सिंहः मनुष्यसम्भाषणं करोति। सिंहभाषा न, सिंहः मनुष्यभाषां वदति, संस्कृतं वदति। पश्यतु, कालिदासस्य
नाटके रघुवंशं यदस्ति तत्र सिंहः अपि संस्कृतं वदति, वयमपि संस्कृतसिंहाः भवेम, संस्कृतं वदेम। संस्कृतं न केवलं पठामः, न केवलं लिखामः, किमपि कृत्वा व्याकरणपठनं लक्ष्यं न। कालिदासस्य यथा इच्छा तथा सिंहः इव वयं संस्कृतं वदामः। सः आश्चर्यचकितं कारयन् सः सिंहः उक्तवान् निजगाद। अतः तात्पर्यम् अवगतम् इति मन्ये। पुस्तके तात्पर्यं स्पष्टं दत्तमस्ति। एषः धेनुं गृहीतवान् सिंहः, एतादृश बलवान् अस्ति दिलीपः, तं मनुकुलश्रेष्ठः इत्युक्ते सः चक्रवर्ती इति बोधयति, पुनः उत्तमः इत्यपि बोधयति। बलवान् अपि अस्ति, उत्तमः अपि अस्ति, बहु विरलमेव एवं किल। अतः आर्यगृह्यः अपि अस्ति, पुनः सः सिंहोरुसत्त्वः अपि अस्ति। सिंहः इव महाबलवान् अस्ति, किन्तु उत्तमजनाः प्राप्तुम् इच्छन्ति इति उत्तमगुणवान् अपि अस्ति, उत्तमपराक्रमशाली अपि अस्ति, उत्तमगुणशीलः अपि अस्ति। इदानीं तस्य किम् अभवत्? हस्तः स्तब्धः इति कारणेन स्वस्य यदभवत् तस्मिन् विषये सः आश्चर्यचकितः। तादृशं तं पुनरपि आश्चर्यचकितं कारयन् कथं मनुष्यध्वनिसम्भाषणेन सिंहः सम्भाषणम् आरब्धवान्। दिलीपसिंहयोः संवादः इति परिचयपाठे अस्ति। इतः परं सः विषयः एतावत्पर्यन्तं यदभवत् तत् स्पष्टमिति मन्ये। पुस्तकस्थं तात्पर्यं पश्येम। इदानीं समासः किञ्चिदिव अस्माभिः पठितः, अतः अत्रत्य पुस्तकस्थं समासविषयं पश्यामः। पुटसङ्ख्या पुटसङ्ख्या 8 पश्यामः। समासः इति पुस्तके दत्तमस्ति। आर्यगृह्यः इति पदमस्ति। आर्याणां गृह्यः षष्ठी तत्पुरुषसमासः इति अस्ति। किन्तु गृह्यः इत्यस्य कः अर्थः? गृहीतुं योग्यः। अत्र अस्ति पश्यतु, ग्रहीतुं योग्यः गृह्यः, एककृदन्तपदं गृह्यः, ग्रहीतुं योग्यः। ग्रहीतुं चेत् प्राप्तुं योग्यः, तद् गृह्यः इति पदं प्राप्तम्। अनन्तरम् आर्याणां गृह्यः इति षष्ठी तत्पुरुषसमासः। पुस्तके गृह्यः इति पदं कथम् आगतम् इति न दत्तम्, अत्र दर्शिकायां दत्तमस्ति, पश्यन्तु। एवमेव अग्रिमं पश्यतु। निगृहीता धेनुः येन सह निगृहीतधेनुः, बि इति दत्तमस्ति पुस्तके। श्लोके वयं पश्यामः बि इति सर्वं दत्तं। निगृहीतधेनुः इत्यस्य समासः एवं दत्तमस्ति। निगृहीता, निगृहीता गृहीता, धेनुः, धेनुः गृहीता येन सह। तृतीयार्थक बहुव्रीहिसमासः स्मरणे अस्ति किल। कृतपरिश्रमः, लिखितपत्रः, पीतक्षीरः, स्पष्टतया अस्ति चेत् पीतक्षीरः अस्माकम् उदाहरणं। पीतं क्षीरं येन सह। एवमेव निगृहीता धेनुः येन सह। वयं जानीमः प्रथमपदं कृदन्तं भवति, तद् रिक्तप्रत्ययः भवति। द्वितीयपदं तस्य कर्मपदं भवति। किं गृहीतं? का गृहीता? धेनुः गृहीता, निगृहीता, नि इति उपसर्गम्। निगृहीता धेनुः, अत्र पुल्लिङ्गमिति कारणेन येन सः धेनुः, सः सिंहः, निगृहीतधेनुः सिंहः। अस्तु, अग्रे मनुष्याणां वाक्, मनुष्यवाक्, तया मनुष्यवाचा, षष्ठी तत्पुरुषसमासः। बहु सरलम्। मनुवंशकेतुः इति अग्रे व्याकरणमस्ति। मनोः वंशः, मनुवंशः, षष्ठी तत्पुरुषसमासः। मनुवंशस्य केतुः, मनुवंशकेतुः, अत्रापि षष्ठी तत्पुरुषसमासः। मनोः वंशः एकषष्ठी तत्पुरुषसमासः, मनुवंशस्य केतुः, मनुवंशकेतुः इति अन्य षष्ठी तत्पुरुषसमासः। द्विवारं तत्रैव। पुनः आत्मवृत्तौ इति पदमस्ति। तत्र आत्मनः वृत्तिः, आत्मन् इति शब्दः, षष्ठी विभक्तिः आत्मनः। पठत् पठतः पूर्वमेव उक्तवान्, हलन्तं सर्वं समानरीत्या भवति, तृतीयातः सप्तमी पर्यन्तम्। आत्मन्, आत्मनः वृत्तिः, आत्मवृत्तिः। मतिशब्दः तथा मतौ, मत्या मतौतः आत्मवृत्तौ इति भवति। अग्रे सिंहः इव उरुसत्वः तम् इति दत्तमस्ति। तस्य उरुसत्वशब्दस्य विवरणम् अत्र नास्ति पुस्तके, अतः दर्शिकां पश्यामः। उरु इति चेत् बहु इति अर्थः, सत्त्वम् इति चेत् बलम् इति अर्थः। अतः उरुसत्वम्, उरु
सत्वं यस्य सः उरुसत्वः इति बहुव्रीहिसमासः। बहुबलं यस्य सः बहुबलः इति चिन्तयतु। समान अर्थः एव उरुसत्वः, बहुबलः, एक बहुव्रीहिसमासः। तदनन्तरं सिंहः इव उरुसत्वः इति, सिंहः इति पदम् उपमानपदमस्ति, उपमानपूर्वपद कर्मधारय समासः अभवत्। किन्तु उरुसत्वपदं बहुव्रीहि एव अत्रापि। अनन्तरं पूर्वपदं सिंहः इति एक उपमानम् आगतम्, अतः सिंहः इव उरुसत्वः, महाबलवान्, बहुबलवान्। बहुबलवान् इति नास्ति, बहुबलः, उरुसत्वः इति अस्ति। अतः बहुव्रीहि समासः तत्र पुस्तके न दत्तम्, अतः तत्र दर्शिकायाम् अस्ति, वयं द्रष्टुं शक्नुमः। एवं वयं किञ्चित् समासविषयमपि प्रथमपुस्तकतः स्वयं द्रष्टुं प्रयत्नं कुर्मः, अग्रे आगच्छामः। वयम् इदानीं शान्तिमन्त्रमुक्त्वा वर्गं समापयामः। सर्वे भवन्तु सुखिनः, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति।